ॐ श्रीसूर्यशतकं महाकवे मयूरप्रणीतम्। जम्भारातीभकुम्भोद्भवमिव ददतः सान्द्रसिन्धूररेणं रक्तासिक्तायुवौघैरुदयगिरितटी धातुधाराद्रवस्य आयान्त्यातुल्यकालं कमलवनरुचे वारुणावो विभूचै भूयासुर्भासयन्तो भुवनमभिनवा भानवो भानवीयाः। भक्तिप्रह्वाय दातुं मुकुलपुटकुटीकोटरक्रोडलीनां लक्ष्मीमाक्रष्टुकामा इव कमलवनोद्घाटनं कुर्वते ये कालाकारान्धकाराननपतितजगत्साध्वसध्वंसकल्याः कल्याणं वः क्रियासुः किसलयरुचयस्ते करा भास्करस्य गर्भेष्वम्भोरुहाणां शिखरुचसिताग्रेषु तुल्यं पतन्तः प्रारम्भे वासरस्यप्युपरतिसमये चैकरूपास्तथैव निष्पर्यायं प्रवृत्तास्त्रिभुवनभवनप्राङ्गणे पान्तु युष्मान् ऊष्माणं सन्तताध्वश्रमजमिव भृशं बिभ्रतो भद्रपादाः प्रभ्रस्यत्युत्तरीयत्विषितमसि समुद्वीक्ष्य वीतावृतीन् प्राङ् जन्तुस्तन्तून्यदा यानतनुभितनुते तिग्मरोचिर्मरीचीन् ते सान्द्रीभूय सज्जः क्रमविशसदशाद दशदशाळी विशालं सत्सत्सम्पादयन्तोऽम्बरममलमलं मङ्गलं वो दिशन्तु। यत्कुर्वन्नोषधीशे मुषितरुचिशुचे औषधी प्रोषिताभा भ्रास्वद्ग्रावोद्गतेन प्रथममिव कृताभ्युद्गतिः पावकेन पक्षक्षेदव्रणाक्सुत इव दृषदो दर्शयन् प्रातरद्रे आताम्रस्तीव्रभानोरनभिमतनुतेस्ताद्गभस्त्युद्गमो वः शीर्णघ्राणाघ्रिपाणिव्रणिभिगरपघनैर्घर्घरा व्यक्तघोषान् दीर्घाघ्रातानघोघैः पुनरपि घटयत्येक उल्लाघयन्यः घर्मांसोऽन्तस्य वोऽन्तर्द्विगुणघनघृणा निर्घ्ननिर्विघ्नवृत्ते दत्तार्घाः सिद्धसङ्घैर्विदधतु गुरुणयः शीघ्रमंहो विघातं बिभ्राणावामनत्वं प्रथममधव तथैवांशवः प्रांशवो वः क्रान्ताकाशान्तराळास्तदनु दश दिशः पूरयन्तस्ततोऽपि ध्वान्तादाच्छिद्य देवद्विष इव बलितो विश्वमास्यस्नुवाना कृच्छान्युच्छाय हेलोपहसितहरयो हारिदस्व हरन्तु उद्गाढेनारुणिं न विदधति बहुलं ये ऋणस्यारुणत्वं मूर्धोधूतौ खलीनक्षतरुधिररुचो ये रथास्व्याननेषु शैलानां शेखरत्वं सितशिखरिशिखास्तान्वते ये दिशन्तु प्रेङ्खन्तः खेखरांसो खचितदिनमुखास्ते मयूखा सुखं वः दत्तानन्दाः प्रजानां समुचितसमयाकृष्टसृष्टैः प्रयोभिः पूर्वाह्णे विप्रकीर्णा दिशि दिशि विरमच्यह्निसंहारभाजः दीप्तांसो दीर्घदुःखप्रभवभवभयोदन्वदुत्तारनावो गावो वः पावनानां परमपरिमितां प्रीतिमुत्पादयन्तु बन्धध्वं सैकहेतुं शिरसि नतिरसाबद्धसञ्झाञ्जलीनां लोकानां ये प्रबोधं विदधति विपुलां भोजषण्डाशयेव ते युष्माकं सचित्तप्रथितपृथुपदप्रार्थनाकल्पवृक्षाः कल्पन्तं निर्विकल्पं दिनकरकिरणाः केतवः कल्मषस्य।